शंकरम केतुरामेशं नागेशं दारुकावणे वाराणसी विश्वेशं नमः कीर्ते हिमालय केदारे भूषितं शिवालये एतानि पार्वती श्रीगानि सानि पार्वतीकरौ सत्तनं पुत्रबाहो सर्वपावनते नागेन्द्रहारामयतिलोचनाय भस्मान्तराग जमहेश्वराय नित्याय सुदाय दिगंबराय तस्मै नमः शिवाय। ओम त्र्यंबकं यजामहे सुगंधे पुष्टिवर्धनम् उर्वारुकं वन्दनां मृत्युर्मोक्षितमामृतात् रत्ने कल्पितमातरं मुदते स्नानं सदिवावरं नानारत्नविभूषितं मोदाङ्कितं चान्दनं जाति चम्पकबिल्वपत्रं रचितं पुष्पं च धूपं सुधां दीपं दीपदयानि दीपशोधि कल्पितां लोलतां वन्दे देवमापतिं गुरुगुरु वन्दे जगत्कारणं वन्दे वन्दनोधरमोदरं वन्दे पशूनावति वन्दे सूर्यसुधाकवनयनं वन्दे मुकुलान्वितं वन्दे भक्तिनाथं च वरदं वन्दे शिवं शङ्करं वन्दे शिवं शङ्करं। सौ भक्तों ने સૌને નવા વર્ષની શુભકામના અને ભગવાન સોમનાથ મહાદેવ તમારી સર્વ પરિવારની મનોકામના પૂર્ણ કરે। આ નવું વર્ષ સુખ શાંતિ સમૃદ્ધિ ધનધાન્ય તેમજ વિશ્વમાં શાંતિવાળું રહે તેવા બ્રાહ્મણના આશીર્વાદ કલ્યાણ ભવંતુ। બોલે સોમનાથ મહાદેવ।